उत्तरद्वारे अथर्ववेद प्रिये अथर्ववेद सेवामवधारय शन्नो देवीरभिष्टाय आपो भवन्तु वीतये शय्योरभिस्रावन्तुनः स्वस्ति उपनिषद्प्रिये उपनिषत् सेवामवधारय वेदमनोच्याचार्येण चार्यों देवासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायां मा प्रमदः आचार्याय प्रियं धर्माहुर्य प्रजानन्दं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि स्वस्ति भगवद्गीता सेवामवधारय यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतभवानी धर्मधर्मम स्वस्ति स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षपर्जन्य पृथिवी स्मस्किशालिनी देशो जंशो बहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पुत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् అందరూ చెప్పండి అధర్మస్య జయోస్తు అధర్మస్య నాశోస్తు ప్రాణిషు సద్భావనాస్తు విశ్వస్య కళ్యాణమస్తు గవాం సంరక్షణమస్తు సంస్కృతస్య అభివృద్ధిరస్తు లోకాః సమస్తాః సుఖినో భవంతు సర్వే జనాః సుఖినో భవంతు సహనా భవతు సహనో భునక్తు సహ వీర్యం కరవావహై तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 वसुदेवाय स्वामिने नमः चतुराचार्यां सामराभ्यां विद्यां वृत्तिमभ्यां गीतोश्रावयामाद्यं भोजयामि आन्दोलनारोहयामि स्मानारोहयामि समस्तराजोभ्या देवोभ्या भक्तिभ्या सर्वोभ्या पूजां समर्पयामि यस्य पुण्याशनामोक्ति